ॐ दत्तात्रेयाय नमः। ॐ अनघाय नमः। ॐ योगाधीशाय नमः। ॐ विघ्नेयाय नमः। ॐ द्वादशाक्षरमन्त्रस्थाय नमः। ॐ सच्चिदानन्दशालिने नमः। ॐ हरये नमः। ॐ कृष्णाय नमः। ॐ उन्मत्ताय नमः। ॐ आनन्ददायकाय नमः। ॐ दिगम्बराय नमः। ॐ ज्ञानसागराय नमः। ॐ सर्वोपकारिणे नमः। ॐ मोक्षदायिने नमः। ॐ महाज्ञानप्रदाय नमः। ॐ अवधूताय नमः। ॐ धर्माय नमः। ॐ धर्मपारायणाय नमः। ॐ धर्मपतये नमः। ॐ सिद्धाय नमः। ॐ चिदानन्दात्मने नमः। ॐ महायोगिने नमः। ॐ अवधूताय नमः। ॐ अनसूयनन्दनाय नमः। ॐ अत्रिपुत्राय नमः। ॐ योगाय नमः। ॐ योगगम्याय नमः। ॐ योगपतये नमः। ॐ योगीशाय नमः। ॐ योगाधीशाय नमः। ॐ योगपारायणाय नमः। ॐ दिव्याम्बराय नमः। ॐ कन्दर्पमोहनाय नमः। ॐ सुरागाय नमः। ॐ विरागाय नमः। ॐ सर्वमन्त्रस्वरूपाय नमः। ॐ सर्वयन्त्रस्वरूपिणे नमः। ॐ सर्वतन्त्रात्मकाय नमः। ॐ सर्वपल्लवरूपिणे नमः। ॐ शान्ताय नमः। ॐ वीतरागाय नमः। ॐ अमृतवर्षिणे नमः। ॐ उग्राय नमः। ॐ अनुग्रहरूपाय नमः। ॐ अघोराय नमः। ॐ गूढाय नमः। ॐ द्विनेत्राय नमः। ॐ त्रिनेत्राय नमः। ॐ डमरुधारिणे नमः। ॐ पिशाचाय नमः। ॐ मुनये नमः। ॐ मौनिने नमः। ॐ गदिने नमः। ॐ शङ्किने नमः। ॐ ज्ञानिने नमः। ॐ श्रीविरूपाय नमः। ॐ सर्वरूपाय नमः। ॐ सहस्रशिरसे नमः। ॐ सहस्राक्षाय नमः। ॐ सहस्रबाहवे नमः। ॐ सहस्रायुधाय नमः। ॐ सहस्रपादाय नमः। ॐ सहस्रपद्मार्चिताय नमः। ॐ पद्महस्ताय नमः। ॐ पद्मपादाय नमः। ॐ पद्मनाभाय नमः। ॐ पद्ममालिने नमः। ॐ पद्मगर्भरुणाक्षाय नमः। ॐ ज्ञानगम्याय नमः। ॐ ज्ञानविज्ञानमूर्तये नमः। ॐ दत्ताय नमः। ॐ भगवते नमः। ॐ महागम्भीररूपाय नमः। ॐ वैकुण्ठवासिने नमः। ॐ शङ्खचक्रगदाशूलधारिणे नमः। ॐ ध्यानिने नमः। ॐ ध्याननिष्ठाय नमः। ॐ वेणुनादिने नमः। ॐ दुष्टसंहारकाय नमः। ॐ शिष्टसम्पालकाय नमः। ॐ प्रसन्नाय नमः। ॐ प्रणुत्ताय नमः। ॐ अष्टैश्वर्यप्रदाय नमः। ॐ वरदाय नमः। ॐ ब्रह्मणे नमः। ॐ विश्वरूपिणे नमः। ॐ शङ्कराय नमः। ॐ आत्मने नमः। ॐ अन्तरात्मने नमः। ॐ परमात्मने नमः। ॐ सर्वव्याधिहराय नमः। ॐ आदिव्याधिनिवारिणे नमः। ॐ दुःखत्रयहराय नमः। ॐ दारिद्र्यद्राविणे नमः। ॐ समस्तगुणसम्पन्नाय नमः। ॐ चिद्रूपिणे नमः। ॐ प्रज्ञारूपाय नमः। ॐ आनन्दरूपिणे नमः। ॐ ब्रह्मरूपिणे नमः। ॐ महाकाव्यप्रबोधकाय नमः। ॐ सच्चिदानन्दरूपाय नमः। ॐ कुटुम्बवृद्धिदाय नमः। ॐ नारायणाय नमः। ॐ अश्रधराय नमः। ॐ वेणुनादिने नमः। ॐ कंदफलादिने नमः। ॐ सद्गुरवे नमः। ॐ श्रीमद्दत्तात्रेयाय नमः।